सवित्रीभिर्वाचां शशिमणिशिलाभङ्गिरुचिभिर्वशिन्याद्या विस्त्वां सहजननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिसुभगैर्वचोभिर्वाग्देवी वदनकमलामोदमग्र एवम् आसीत्। श्लोकः भारतीयतृतीयबीजस्य श्लोकः आसीत्। सवित्रीभिर्वाचां शशिमणिशिलाभङ्गिरुचिभिः वशिन्याद्या विस्त्वां सहजननि सञ्चिन्तयति यः कर्ता काव्यानां भवति महतां भङ्गिसुभगैर्वचोभिर्वाग्देवी वदनकमला मोदम अस्यैव अपरः यत् क्रीडा रोगादि यत् नाशकं भवति तस्यापि सौन्दर्यलहर्यां प्रयोगः अस्यैव बीजस्य सौन्दर्यलहर्यां प्रयोगः वर्तते। ये तृतीयस्य काम्यप्रयोगः वर्तते। ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया। सुधाधारा सारे चरणन ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टान् दृष्ट्या सुखेति सुधाधारशिरया। तो अस्य एकस्तु महासारस्वतम् इति अस्य फलं भवति, द्वितीयं भवति रोगादिनाशकत्वं मृत्युञ्जयध्यानम् अपि भवति तृतीयबीजस्य। तत्रता म्यूट् वर्तते स्वामीचरण। तृतीयकूटस्य एकस्तु भवति मृत्युञ्जययोगः रोगादिप्रशमनार्थं, द्वितीयं भवति सारस्वतं प्रयोगः। किरन्तीमङ्गेभ्यः कुत्किरणनिकुरं वा अमृतरसं हृदि त्वां ध्यायेत्यः हिमकरशिलामोदिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरपृष्ठान् दृष्ट्या सुगयति सुधाधारशिरः। एवं सौन्दर्यलहर्याम् अन्यत्रापि तन्त्रागमेषु प्रयोगक्रमे अस्य तृतीयबीजस्य शक्तिपातादि सामर्थ्यं वर्तते। तर्हि एव अत्र दाने स्वयं प्रशमनार्थ रोगान् प्रशामयति, सारस्वतं प्रयच्छति, यद्वा अन्येषां कृते अपि एतेषां सम्पादने साधकस्य योगिनः सामर्थ्यं जायते। शारीरिक अंतराधिकरणं चलते। भेद व्यपदेशाच्च चलति स्वामीचरण। भेद व्यपदेशाच्च। भेद व्यपदेशात् अन्यः नहीं, केवलं भेद व्यपदेशात्। जी अष्टा अष्टादशमः भेद व्यपदेशात् च
चलो पठ्यताम्। अस्यां महोपनिषदि परमेश्वर हिरण्यगर्भयो भेदो व्यपदिश्यते कारणत्वेन कार्यत्वेन च यो देवानां प्रथमं पुरस्ताद् विश्वाधिको रुद्रो महर्षि हिरण्यगर्भं पश्यते जायमानं महापनिषदीय द्वादशः मंत्र इति अतो हिरण्यगर्भादे सर्वप्रपञ्चस्य कारणत्वम् अमीश्वरस्येति सिद्धम्। हिरण्यगर्भस्य सर्वकारणत्वं सिद्धम्। हिरण्यगर्भस्य सकलकारणत्वं कथम्? ये अत्र पूर्वपक्षः वर्तते। हिरण्यगर्भस्य सकलकारणत्वं न तु परमेश्वरस्य इति पूर्वापक्षः। उत्तरपक्षः आसीत् हिरण्यगर्भस्य अभेदात् जगत्कारणत्वम्। उत्तरपक्षः। सिद्धान्तस्तु भेद अतः च अस्यां महोपनिषदि, ये महोपनिषत् इति पदेन अत्र उत्तरनारायण महानारायणीयम् अत्र उल्लिखितम्। अस्यां महोपनिषदि अस्यां सूत्रे तु अस्मिन्निति पदम् उपनिषद्ग्रन्थाभिप्रायम्। तथा च अस्यामेव उपनिषदि एव नाम पूर्वं यत् प्रोक्तं किं नारायण नारायण उपनिषत् अपरः भवति, महानारायण उपनिषत् अपरः भवति। अतएव महोपनिषदि इति महानारायण उपनिषद् इत्यस्यैव अत्र प्रसङ्गः इति विशिंशितुम् इति ज्ञापयितुं महोपनिषदि इति पदं प्रयुक्तम्। अस्यां सूत्रे तथा च अस्यामेव महोपनिषदि शिवहिरण्यगर्भयोः भेदे व्यपदिश्यमाने सन्निहिते तदभिप्रायेण तदअभेदाभिप्रायेण यतप्रसूतः जगत्प्रसूति इत्यादिना जगत्प्रसूतिकारणत्वादिवर्णनम् इति नयनम् अत्यन्तम् अयुक्तम् इति कारणम् इति जगत् प्रसूतिकारणत्वादिवर्णनम् इति नयनम् अत्यन्तम् अयुक्तम् इति भावः। देवानाम् इति मंत्रः शास्त्रयोनित्वाधिकरणे अवसाने व्याख्यातः। शास्त्र योनित्वे यो देवानां, ये रुद्रो महर्षि इति संपूर्णं मंत्रं वर्तते। ननु ब्रह्मणसकाशात् रुद्रस्य उत्पत्ति बहुषु प्रदेशेषु आम्नायते। ब्रह्मणसकाशात् रुद्रोत्पत्तिः ये रामचंद्र महाभागा शतपथ ब्राह्मणे वर्तते। तत्र सकाशात् नहीं, ब्रह्मणः ललाटात् रुद्रोत्पत्तिः इति वर्तते। एवम् आचार्य। बहुषु प्रदेशेषु आम्नायते, विरोधार्थम् अयं मन्त्रः इति व्याख्यातव्यः। महर्षि योगबलेन कालत्रय वृत्तान्त साक्षात्कार समर्थो रुद्रः स्वाविर्भावात् प्रागेव जातं स्वजनकं हिरण्यगर्भं जायमानावस्था विशिष्टं योगबलेन साक्षात् कृतवान्। तो अत्र कार्यत्वेन यो देवानां प्रथमं पुरस्ताद् विश्वादिको रुद्रो महर्षि इति हिरण्यगर्भं पश्यत जायमानम् अनेन हिरण्यगर्भादेः सर्वप्रपञ्चस्य कारणत्वम् ईश्वरस्य इति सिद्धम्। अन्यथा परस्पर विषये विरोधेन अप्रामाण्यापत्तिः। तत्र क्वचित् हिरण्यरुद्रस्य ललाटात् ब्रह्मणा ललाटात् रुद्र ब्रह्मणा उत्पत्तिः। ईश्वर प्रतिभिज्ञायां कारणमलम् ईश्वरे भवति कारणमलम्। तो कारणमलस्य एव प्रायशः यद्यपि शुद्धविद्यायाः एव प्रसरोन्मेषदशायां चैत्य अतिरिक्तचैत्यदशायां चिदा चैत्यातिरेकेण आच्छन्नायाः चितेः तदानीमेव प्रसरोन्मुख्यं मायाधस्तनीयानां तत्र मायाधस्तनीयानां मायाप्रमातुः वा उत्पत्तिः इति श्रूयते। प्रायशः एवं मन्यते, किन्तु तत्र लिखति अभिनवगुप्ताचार्यः यत् वस्तुतस्तु कर्मणमलस्य एव
कर्मणस्य कारणमलस्यैव जगत्कारणत्वं कर्मणमलं भवति शुभाशुभवासनामयत्वम् इत्यादि अस्यैव जगत्कारणत्वं मुख्यतः मन्यते आगमिकैः। तो अत्र अन्यत्र ब्राह्मणे ब्राह्मणो नारायणाद् वा संहारकत्वात् किञ्चित् उपरि उपरि क्रियते। यथा शतपथब्राह्मणे ब्रह्मणः ललाटात् ऋतुत्पत्ति इति लिखितं। क्वचित् रुद्रः तो एवं शैवागमिकानां मते तु कारमणस्य ईश्वरसम्बन्धी रुद्रसम्बन्धी कारणमलस्य एव मुख्यतः कारणत्वं वर्तते। एवं व्याख्याने यदि उभयत्र अवैदिकव्याख्यानम् उपसंहारव्याजे निराकृत अन्यथा परस्परविरोधेन अप्रामाण्यापत्तेः यदि तत्र यदि तत्र प्रमाणेष्वेव पौर्वापर्यविरोधः स्यात् अन्योन्यविरोधः स्यात् तो तत्र अप्रामाण्यप्रसङ्गः आपतति। अप्रामाण्ये सति अप्रामाण्य अवैदिक अन्यथा परस्परविरोधेन अप्रामाण्यापत्तेः अवैदिकव्याख्यानम् उपसंहारव्याजेन निराकरोति। अतो हिरण्यगर्भादेः सर्वप्रपञ्चस्य कारणत्वम् अपि कारणत्वं ईश्वरस्य इति सिद्धम्। हिरण्यगर्भादेः सर्वप्रपञ्चस्य कारणत्वं तत्र प्रोक्तं यो ब्रह्माणं विदधाति पूर्वं तत्र विदधाति पूर्वम् इति तत्र विदधाति अस्मिन् विदधाति इति पूर्वमेव विद्यमानस्य धारणा वा यद्वा उत्पन्नस्य स्थितिः अत्र किम् अभिप्रेतम् अस्मिन् मन्त्रे द्विधिमावाग जी संपदा पुनन्ते संपदा नारायण यो ब्रह्माणं विदधाति पूर्वं यो वै तनाश परिणोति तस्मै। अत्र ये विदधाति अस्मिन् ये गुधाएं धारण पोषण यो जी पद धातु मंत्रे अस्य अर्थः धारणार्थं वा पोषणार्थं वा यदु हाँ विदधात् एकैः उत्पादयति त्रयमपि जी त्रयाणाम् उत्पत्ति अपि शक्यते धारणम् अपि शक्यते। और तो अत्र लिखति स्पेकण्ठाचार्यः अतो हिरण्यगर्भादेः सर्वप्रपञ्चस्य कारणत्वम् ईश्वरस्य इत्युक्तम्। प्रपञ्चस्य अपि कारणत्वं हिरण्यगर्भस्य अपि कारणत्वं। तो कार्यब्रह्मणः अपि प्रपञ्चान्तरवर्तित्वम् अपि भङ्ग्या भवति एव। शर्ममाभागः कार्यब्रह्म प्रपञ्चे अन्तर्भूतः यद्वा प्रपञ्चातीतः। आचार्य कार्यत्वात् प्रपञ्चान्तर्गत एव कार्यत्वात् एव। तो पृथक् उल्लेखे असति अपि हिरण्यगर्भस्य प्रपञ्चस्य च कारणत्वं परमेश्वरस्य एव इति तावता साधितम्। सत्यम्। कल्पभेदेन व्यवस्थितिरिति चेत् किमत्र तत्र अवैदिकव्याख्यानम् उपसंहारव्याजेन निराकरोति। अतः अयमाशयः एवं व्याख्यानेऽपि कथं विरोधः समाहितो भवति। रुद्रस्य क्वचित् ब्रह्मणः क्वचित् नारायणादपि दृष्टयुत्पत्तिः श्रूयते। कल्पभेदेन व्यवस्थितिरिति चेत् किमत्र सा व्यवस्था न प्रवर्तते येन इत्थं व्याख्यातव्यं स्यात्। तो कल्पभेदेन कदाचित् व्यवस्था स्यात् कदाचित् रौद्रकल्पे पौष्करकल्पे कदा कस्मिंश्चित् कल्पे रुद्रात् ब्रह्मणादीनां ब्रह्मणः उत्पत्तिः कस्मिंश्चित् कल्पे ब्रह्मणः रुद्रात् उत्पत्तिः। तो एवं विधा व्यवस्था शक्यते तच्च निराक्रियते। रुद्रस्य अयमाशयः एवं व्याख्यानेऽपि कथं विरोधः समाहितो भवति तत् अवैदिकव्याख्यानम् उपसंहारव्याजेन निराकरोति। रुद्रस्य क्वचित् ब्रह्मणः क्वचित् नारायणादपि उत्पत्तिः श्रूयते। नारायणादपि श्रूयते क्वचित् ब्रह्मणापि श्रूयते। ये रुद्रस्य नारायण श्रीमद्भागवते प्रसङ्गः वर्तते। यदि हासं
ये ये भगवतः ये श्रीमद्भागवते अस्य प्रसङ्गः वर्तते। जन्मोन्मादकरी च माया लोभोत्तरोष्ठो किं वर्तते लोभः उत्तरः ओष्ठः अधरः लोभोत्तरोष्ठो तत्र रुद्रः अपि रुद्रस्यापि प्रसङ्गः वर्तते। तो तत्र रुद्रः अहङ्कारस्य अभिमानी क्षेत्रज्ञ विपेक्षया रुद्रः वर्तते। ततः अजायत इति पदे रुद्रस्य तत्र उत्पत्तिः तत्र मन्ये न स्वीक्रियते। कल्पभेदेन व्यवस्थितिरिति चेत् किमत्र सा व्यवस्था न प्रवर्तते येन इत्थं व्याख्यातव्यं स्यात्। श्वेताश्वतर पाठ अनध्ययन प्रयुक्तं चेदं व्याख्यानम्। श्वेताश्वर पाठे यतो हि कीदृशं ये कल्पभेदेन यद् अन्योन्यस्मात् अन्योन्य उत्पत्तिः तत्र श्वेताश्वतर पाठे न अधीयते इति चेत् तत्र हि द्वितीयाध्याये यो देवानां प्रभवश्चोद्भवश्च विश्वाधिको रुद्रो महर्षिः हिरण्यगर्भं जनयामास पूर्वं सनो बुद्ध्या शुभया संयुनक्तो एवं हेरत्र वर्तते। माण्डुक्ये अपि वर्तते। माण्डुक्ये किं वर्तते एषोऽन्तर्याम् एष योनिः सर्वस्य प्रभाप्ययौ हि भूतानां। तत्र मकारवाच्ये ईश्वर एव योनिः सर्वस्य भूतानां प्रभवः अप्ययश्च। प्रभवः भवति उत्पत्तिः, अप्ययः भवति संहारः। अतः तदनुसारेण तदीयश्चतुर्थाध्यायपाठे तदीय श्वेताश्वतर उपनिषदि चतुर्थाध्यायपाठे तैत्तिरीयपाठे च पश्यत इत्यस्य प्राग्वर्णित एव अर्थो ग्राह्यः। प्राग्वर्णित अर्थः पश्यत तेन यो देवानां हिरण्यगर्भः पश्यत इति वस्तुतस्तु नात्र कल्पभेदेन व्यवस्था। तो येषां मते कल्पभेदेन क्वचित् रुद्रात् ब्रह्मणः उत्पत्तिः, क्वचित् ब्रह्मणः ललाटात् रुद्रोत्पत्तिः इति कल्पभेदेन व्यवस्थापयितुं शक्यते। तन्न स्वीकृतं शिवार्कमणिदीपिकायाम् अप्पय्यदीक्षितेन। वस्तुतस्तु नात्र कल्पभेदेन व्यवस्था, किन्तु परमशिवात् ब्रह्मणः उत्पत्तिः अस्मिन् मन्त्रे प्रतिपाद्या। यो देवानां प्रभवोद्भवश्च विश्वाधिको रुद्रो महर्षिः। वस्तुतस्तु नात्र कल्पभेदेन व्यवस्था। अन्यत्र ब्रह्मणो नारायणाद्वा संहाराद् संहार रुद्रस्य उत्पत्तिः प्रतिपाद्या इति व्यवस्था। ब्रह्मणो नारायणाद्वा अन्यत्र अस्मिन् श्वेताश्वर उपनिषद व्यतिरिक्ते क्वचित् ब्रह्मणः रुद्रस्य उत्पत्तिः, क्वचित् नारायणात् रुद्रस्य उत्पत्तिः। नारायणस्य उत्पत्तिः नारायणात् रुद्रस्य उत्पत्तिः श्रीमद्भागवते क्वचित् वर्तते। भवता स्मर्यते द्विवेदी महाभाग? कौन पता? नारायणात् जी। भ्रुवोस्तु संध्ययोस्तेजः। अच्छा, तैतीस करने स्वामी पता? तृतीय स्कंदे लोभोत्तरो जी। लोभोत्तरोष्ठौ उत्तरोष्ठः अलोभोत्तरोस्थो जी किंचित स्मृति न स्मरे। एवं अस्मिन्नेव कस्मिंश्चित् अध्याये रुद्रस्य उत्पत्तिः नारायणात् श्रूयते। तत्र वर्णितम्। कः मधुसूदन जी? महाराज जी के चरणों में दास का प्रणाम। नारायण भगवान सर्वं कुशलम भव। जी महाराज जी, आपकी कृपा है। महाराज जी की कृपा है। मैं आ गया, दिल्ली आ गया, आज ही आया महाराज जी। अच्छा, कथा संपन्न। जी, कथा संपन्ना बहुत ही। अच्छा, तो आपके दर्शन की इच्छा थी महाराज जी। श्वः परश्वः 1 तारिकायां तत्र अस्माभिः भण्डारा क्रियते। अच्छा,
तो तत्र भवता अवश्यमेव उपस्थेयम्। ठीक है महाराज जी, इसके समय महाराज जी? प्रान्न एव, अपराह्न एव। न प्रान्न, प्रान्न अपराह्न नहीं, द्वादशवादनात् पूर्वम्, दश दशवादनपर्यन्तं तत्र प्राप्यताम्। अच्छा महाराज, ये कोठी में सिविल। हाँ जी, हाँ जी। ठीक है महाराज, मैं जरूर आऊंगा। अच्छा अच्छा, नारायण। वस्तुतस्तु नात्र कल्पभेदेन व्यवस्था, तो कल्पभेद इति युक्तिः न स्वीक्रियते, किन्तु परमशिवात् ब्रह्मणः उत्पत्तिः अस्मिन् मन्त्रे प्रतिपाद्यते। यो देवानां बृहश्चोदश्च विश्वादिगो रुद्रो महर्षिः, अस्मिन् मन्त्रे देवानाम् अर्थात् हिरण्यगर्भादीनामपि प्रभवः उद्भवश्च हिरण्यगर्भं जनयामास पूर्वम्। तत्र रुद्रः महर्षिः इति पाठात् हिरण्यगर्भं जनयामास पूर्वम्। अतस्तदनुसारेण तदीय चतुर्थाध्याय पर, किंतु अन्यत्र ब्रह्मणो नारायणाद्वा संहाररुद्रस्य संहारकरुद्रस्य उत्पत्तिः प्रतिपाद्या इति व्यवस्था। अत्र हि दहरविद्योपास्यतया निर्धारणीयस्य अस्य विभूतिषु सब्रह्मा सशिव इन्द्रः सोऽक्षरः परमस्वराड् हृदं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। तत्र इति रुद्रा संहाररुद्रोऽपि गृहीतः। तत्र संहार नारायणात् ब्रह्मणः ललाटात् यः रुद्रोत्पन्नः स भवति संहाररुद्रः। तत्र भागवते प्रसङ्गः अपि वर्तते, यदि रुद्रस्य आदौ रौद्रसर्गः सर्वादौ अभूत्, ब्रह्मणः सकाशात् यदानीं हिरण्यगर्भेण ब्रह्मणा सृष्टिप्रपञ्चः संकल्पितः उत्पादितः, तस्य पूर्वं रौद्रसर्गः आसीत्। तत्र सर्वे भूता प्रेता पिशाचा दानवा नानाविधाः तत्र औपसर्गिकानां तदानीम् उत्पत्तिरभूत्। तो अतएव रुद्रस्य हिरण्यगर्भस्य पूर्वत्वम् अपि वर्तते। रौद्रसर्गस्य हिरण्यगर्भसर्गात् अपि पूर्ववर्तित्वं शास्त्रेषु लिखितम्। किन्तु अत्र परमशिवात् ब्रह्मणः उत्पत्तिः अस्मिन् मन्त्रे श्वेताश्वतरश्रुतिः विश्वाधिको रुद्रो महर्षि इत्यत्र हिरण्यगर्भं जनयामास पूर्वम् इति रुद्रात् एव हिरण्यगर्भस्य उत्पत्तिः इति प्रतिपादयति। अत्र हि दहरविद्योपास्यतया निर्धारणीयस्य अस्य विभूतिषु सब्रह्मा सशिवः सेन्द्रः, तो यत्र सब्रह्मा सशिवः सेन्द्रः सोऽक्षरः परमस्वराट् इति ये कमुद्दिश्य एवं प्रोक्तम्, नारायण उद्दिश्य। तस्याः शिखायां मध्ये परमात्मा अवस्थितः, तत्र ब्रह्मा विष्णुः वा रुद्रः वा शिवः वा इति नाम न वर्तते। नीलतो वेदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्वत्यनुपमाः, तस्याः शिखायां मध्ये परमात्मा व्यवस्थितः। महानारायणीये यः दीपशिखाकारः तस्य मध्ये अणिर्व्योर्ध्वा नीवारशूकवत्तन्वी, नीवार नीवारस्य शूक इति भवति, तस्य एक शूक तस्य अग्रभागः, निवार फलकस्य तस्य अग्रभागे शूकसदृशम् अतीव तीक्ष्णं सूक्ष्मं भवति। तादृशं निवारशूकवत्तन्वी पीता भास्वत्यनुपमाः, पीता भासमानाः पीतवर्णा सुवर्णवर्णा या दीपशिखायाः अग्रभागः वर्तते, तं परमात्मानम् उद्दिश्य तस्याः शिखायाः मध्ये परमात्मा व्यवस्थितः। तो सब्रह्मा सशिवः सेन्द्रः इति रुद्रो विगृहीतः। सशिवः सब्रह्मा सशिवः सेन्द्रः सोऽक्षरः परमस्वराट् हृदं सत्यं परं ब्रह्म इत्यादिषु तत्र परमात्मनः एवं ब्रह्मरूपत्वं शिवरूपत्वं इन्द्ररूपत्वं संहाररूपत्वं वा प्रतिपादितम्। क्यों जी बॉबी जी, समझिए ना? जी स्वामी। नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते, अतएव पुनरेव नारायणस्योऽन्यकामात् सोऽन्यत कामो मनसा ध्यायत, तस्य ध्यानान्तस्थितस्य ललाटात् स्वेदो पतत्। ता
इमा आपः प्रतता आसुः तासु तेजो हिरण्मण्डलं तत्र ब्रह्मा चतुर्भुजो जायत। अत्र नारायणात् ब्रह्मा नारायणात् रुद्रः और नारायणादेव कस्य हिरण्यगर्भ ब्रह्मस्य उत्पत्तिः इति अन्यत्र प्रतिपादितम्। तस्य ध्यानान्तस्थितस्य नारायणात् रुद्रः रुद्रस्य ध्यानान्तस्थितस्य ललाटात् स्वेदो अपतत्। ता इमा आपः प्रतता आसुः तासु तेजो हिरण्यमण्डम् तासु अपसु तेजः हिरण्मण्डम् तेजः जातः तत्र ब्रह्मा चतुर्मुखो अजायत। तृतीये अथ पुनरेव नारायणः सो अन्यत् कामो मनसा ध्यायत तस्य ध्यानान्तस्थस्य ललाटात् त्र्यक्षरशूलपाणि पुरुषो जायत। शतपथ ब्राह्मणे ब्रह्मणः सकाशात् नहीं ब्रह्मणः ललाटात् रुद्रोत्पत्तिः इति लिखितम्। बिभ्रत सत्यं ब्रह्मचर्यं तपो वैराग्यम् इत्यादि श्रुत्यन्तरयोः ब्रह्म सहपाठात् एतो द्वौ विबुधश्रेष्ठौ प्रसादक्रोधजौ मम। विबुधश्रेष्ठौ प्रसादजः कः? ब्रह्म। क्रोधजः रुद्रः। तत्र मन्युः भगवतः नारायणस्य क्रोधात् रुद्रस्य उत्पत्तिः यद्वा रुद्रात् क्रोधोत्पत्तिः इति वा लिखितम्। इदानीं क्वचित् कदानीं सति प्रसङ्गे पुनः अवलोकयिष्यामः। किञ्चिदुपरि क्रियते बालक ततो मे सहसोत्पन्नः प्रसादो मुनिपुङ्गवः चतुर्मुखस्ततो जातो ब्रह्मालोकं पिता। अच्छा, नारायणात् प्रसादात् ब्रह्मा और अंतरे अभवत क्रोधः कस्मात् जित कारणात् तदा आत्मनो मुनि शार्दूला तत्र देवो महेश्वरः। तस्मात् अभवत क्रोधः कस्माच्चित् कारणात् तत्र क्रोधः अभूत् तस्मात् क्रोधात् देवः महेश्वरः जातः। रुद्रः क्रोधात्मको जिज्ञे शूलपाणि त्रिलोचनः तेजसा सूर्यसङ्काशत्रैलोक्यं संहरन्निव इति कूर्मपुराणे नारायणवचनैः उपब्रह्मणात् च रुद्रशब्देन स एव मूर्त्यन्तर्गतो संहाररुद्रो गृहीतः। एवं शतपथब्राह्मणादिषु ब्रह्मण उत्पन्नत्वेन प्रतिपादितः स एव संहाररुद्रः। ब्रह्मणा उत्पन्नत्वेन प्रतिपादितः स एव संहाररुद्रः। तत्र एकः संहाररुद्रः पृथक् परिकल्प्य और तदनन्तरं रुद्रः महर्षि विश्वातीतः रुद्रो महर्षि तस्य सकाशात् त्रिदेवानाम् उत्पत्तिर्भवति अर्थात् स एव परमेश्वरः तस्यैव जगत्कारणत्वं न तु हिरण्यगर्भस्य इति सिद्धान्तितम् अस्मिन् ग्रन्थे। एवं शतपथब्राह्मणादिषु ब्रह्मणोत्पन्नत्वेन प्रतिपादितः स एव रुद्रः स एव संहाररुद्रः। कथं ब्रह्मप्रभवस्य हि रुद्रस्य स्थाणुरित्यसाधारणं नाम। ये स्थाणुः नाम रुद्रस्य कथमभूत्? यदि ब्रह्मणः सकाशात् उत्पन्नः तर्हि तस्य तु ब्रह्मणः संकल्पात् ब्रह्मणः तत्र स्थाणु इत्यादि असाधारणं नाम कथं भवति? यथा उपेन्द्रस्य विष्णुः इति नाम तथा यथायाः यदूद्वहस्य कृष्ण इति ब्रह्मप्रभवं ब्रह्मनियोगात् सृष्टौ प्रवृत्तं हीनान् एव सृजन्तम् एवं भूताः प्रजामास्राक्षी इति पुनर्वचन ब्रह्म तत्र जरामरणहीनानेव सृजन्तम् एवं भूताः प्रजामास्राक्षी इति पुनर्ब्रह्मवचनात् सृष्टेर्निवृत्तं रुद्रं प्रस्तुत्य स्वात्मजैरेव तैरुद्रे निवृत्तात्मा व्यतिष्ठत। स्थाणुत्वं तेन तरया आसीत् तस्यासीत् देवदेवस्य शूलिनः। तो निवृत्तात्मा ये यथा यदि ब्रह्मणः सकाशात् उत्पन्नः तो ये रुद्र इति स्थाणुः इति असाधारणं नाम रुद्रस्य कथं स्यात् कथम् अभूत्? तो अस्य उदाहरणं ये कौर्मवचनम् एव एतावता उदाहरितम्। यथा उपेन्द्रस्य विष्णुः इति यथा वा यदूद्वहस्य कृष्ण इति नाम भवति तथैव ब्रह्मप्रभवं ब्रह्मविनियोगात् सृष्टौ प्रवृत्तं ब्रह्मप्रभवं ब्रह्मणः रुद्रः आदिष्टः।
तत्र ब्रह्म इति पदेन मन्ये नारायणः आदिष्टः, नारायणेन आदिष्टः रुद्रः सृष्टिम् अकरोत् और यदानीं सृष्टिं करोति तदानीं बहु औपसर्गिका बहुविधा उत्पन्ना, ते कदनं कुर्वन् आसन्। तदानीं ब्रह्मणः निवारिता हिरण्य ब्रह्मणा निवारिताः यद् स्थाणुवत् ब्रह्मणा निवारिताः यत् एवं भूता प्रजा महास्राक्षीः एवं भूता प्रजा ये बहु ये तो जगदीं विप्लव इदानीं जगदी नैवोत्पन्ना विप्लवका पूर्वमेव उत्पन्नाः एवमेव प्रजा महास्राक्षीः इति पुनर्ब्रह्मवचनात् सृष्टिर्निवृत्तं रुद्रं प्रस्तुत्य स्वात्मजैरेव तैः रुद्रैः निवृत्तात्मा व्यतिष्ठत। यद्यपि रुद्रः ब्रह्मणः सकाशात् उत्पन्नः ब्रह्मणः एवं विधा प्रजा महास्राक्षीः इति निवारिताः तेन सा व्यतिष्ठत अर्थात् स्तंभवत् स्थाणुवत् स उपरतः स्थाणुत्वं तेन तस्यासि देवदेवस्य शूलिनः। पूर्वपुराणे शिवस्य स्थाणुरिति असाधारणनामस्य व्याख्यानम् एवं अतः प्रवृत्तिदेवोऽसौ न प्रसूते शिवाः प्रजाः। अत्र शिवा इति यदि अशिवाः प्रजा इति स्यात् चेत् अस्य बहु किं स्पष्टतरो अर्थः अलगत्। ततः प्रभृति असौ देवः अशिवा प्रजाः न प्रसूते ऊर्ध्वरेता स्थिता स्थाणुर् यावद आभूत संप्लवम् इति ये ऊर्ध्वरेताः स्थाणवः आभूत संप्लव पर्यन्तम् आभूत संप्लव भूत पंचभूता ये आभूत संप्लव पर्यन्तम् पंचविधासु प्रलयेषु दिलप्रलयात् अपि पूर्वं भवति भूत संप्लव तावत् इमे सर्वे स्थाणवः ऊर्ध्वरेतसः भवन्ति। ततः प्रभृति विश्वात्मा न प्रसूते शिवाः प्रजाः। एकवारं ब्रह्मणा निवारितः तदनन्तरं विश्वात्मा शिवः प्रजां न प्रसूते अर्थात् शिवस्य किं संहारकत्वात् संहारकर्मसु एव शिवस्य कौशलं विद्यते न तु उत्पत्तौ। स्थाणुवत् निश्चलो यस्यात् यस्मात् स्थिता स्थाणु अधस्मृतः इत्यादित्यपुराणे च स्थाणुशब्दस्य तन्नामत्व प्रतिपादनात्। तो तत्र असाधारणत्वं स्थाणु इति नाम ब्रह्मणः सकाशाद् उत्पन्नस्यपि शिवस्य स्थाणु इति असाधारणं नाम कथम अभूत् इति कौर्मवचनात् और आदित्य पुराणवचनात् वचनानाम् उदाहरणेन साधितम् अप्पय्य दीक्षितेन। उपास्यते तिग्मतेजावृतो भूतैः सहस्रशः इति मैनाके शिवस्य सन्निधानम् उक्त्वा मैनाकपर्वते नरनारायणौ ब्रह्मा यमस्थाणुश्च पंचमः। पंचदेवता मैनाक पर्वते ये मैनाके शिवस्य सन्निधानम् मुक्त्वा ये मैनाक पर्वतः समुद्रे भवति किम्? मैनाक्यः हनुमता स्पृष्टः पातालं गतः तस्य मैनाकेव नाम आसीत्। स्थाणुशब्दस्य तन्नामत्व प्रतिपादनम्। स्थाणुनामनश्च रुद्रस्य महाभारते सभापर्वणि तत्र भूपतिः भूतपतिः सृष्ट्वा सर्वान् लोकान् सनातनः उपास्यते तिग्मतेजावृतो भूतैः सहस्रशः। तो ये सनातनः लोकः यदानीं भगवतः आदिष्टः सृष्ट्यर्थं भगवान् रुद्रः आज्ञापितः तो रुद्रे तदानीं ये रुद्राः ये समुत्पन्नाः ते दिग्मतेजाः भूतैः सहस्रशः आवृता ते तदानीन्तना उत्पन्ना भूतादयः ते सर्वे रौद्र सर्गे ये सृष्टाः ते सर्वे इदानीमपि तत्र भूतपतिं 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 भूतपतिः तेभ्यः आवृतः इदानीमपि तिष्ठति इति मैनाके शिवस्य सन्निधानं मुक्त्वा नरनारायणौ
ब्रह्मा यमः स्थाणुश्च पंचमः उपासते यत्र परम सहस्रयुगपर्ययः इति उपासकयेषु परिगणनं कृतम्। ये महाभारते सभापर्वणि मैनाक इति नामधेये पर्वते एतेषां रुद्रस्य स्थितिः यद्वा पंचानां नरनारायणाभ्यां नरनारायणयोः ब्रह्मणः यमश्च और स्थाणोः तत्र स्थितिः उक्तं। तस्मिन् मैनाकपर्वते सहस्रयुगपर्यन्तं तेभ्यः उपास्यते तपश्चर्यते। राजधर्मे च भूयस्स भगवान् ध्यात्वा चिरं शूलवरायुधः तस्य तस्य निकायस्य चकारैकैकमीश्वरम्। शूलवरायुधः भगवान् शिवः स भगवान् शिवं ध्यात्वा तस्य तस्य निकायस्य एकैकम् ईश्वरम् अर्थात ब्रह्मादीन् सृष्टवान्। देवानाम् ईश्वरं चक्रे देवं दशशते क्षणं यमं वैवस्वतं जापि पितॄणाम् अकरोत् पतिम् अतएव पितॄणां परेतानां वैवस्वतं यमम् उत्पाद्य तस्य तेषां पितॄणां पतिम् अर्थात् परेतराट् इदानीमपि यमस्य पर्यायः परेतराट् इति भवति। रुद्राणां विशेषाणं गोत्पारं विदधे प्रभुः महात्मानं महादेवं विशालाक्षं सनातनं तस्य शिवनियम्येषु परिगणनं कृतं। विशालाक्ष इति स्थाणुनाम्नो रुद्रस्य नामान्तरम्। तो इहापि रुद्रस्य संहाररुद्रः अत्र नाभिप्रेतुं तत्र संहाररुद्र यद्भवता उच्यते तस्य शिवपदेन अपि तस्य उल्लेखः विद्यते महाभारतादौ इति अनेन उत्तरपक्षः अत्र प्रस्तुतम्। कृतं विशालाक्ष इत्यादि स्थाणुनाम्नो रुद्रस्य नाम्नान्तरं राजधर्म एव प्रदेशान्तरे ब्रह्मप्रणीतं नीतिशास्त्रं प्रस्तुत्य ततस्तां भगवन्नीतिं पूर्वं जग्राह शङ्करः। तो ब्रह्मणा नीतिशास्त्रं विरचितं तं नीतिशास्त्रं शङ्करः जग्राह। शङ्करः ब्रह्मणः सकाशात् नीतिशास्त्रम् अधिगतवान्। राजधर्म एव प्रदेशान्तरे ब्रह्मप्रणीतं नीतिशास्त्रं प्रस्तुत्य ततस्तां भगवन्नीतिं पूर्वं जग्राह शङ्करः बहुरूपो विशालाक्षः शिवस्थाणुरुमापतिः इति तस्य तत्र प्रयोगात्। अनन्तरं स देवः सर्वभूतात्मा महादेवः सनातनः असङ्ख्याता सहस्राणां रुद्राणां स्थानम् अप्ययम्। ये असङ्ख्याता सहस्राणां रुद्र्यामपि अस्य उल्लेखः वर्तते। असङ्ख्याता सहस्राणि जे रुद्रादि भूम्यां मा ते गागुं सहस्रयोजने स्वधन्वानि तन्मसि। असङ्ख्याता सहस्राणि जे रुद्रादि भूम्यां मा ते गागुं सहस्रयोजने वदन्वानि तन्मसि। ये असङ्ख्याता रुद्राः तत्र उत्पन्ना। अनन्तरं देवः सर्वभूतात्मा महादेवः सनातनः एकः सन् असङ्ख्यातसहस्राणां रुद्राणाम् अव्ययं स्थानं प्राप्तवान्। युगानाम् आयुषो ह्रासं विज्ञाय भगवान् शिवः सचिक्षेप ततः शास्त्रं महार्थं ब्रह्मणा कृतं वैशालाक्षमिति इति प्रोक्तं तदिन्द्रः तत् प्रपद्यते। तो युगानाम युगमानेन आयुमानम् अपि ह्रसति। तो इयन्मानं ब्रह्मणा प्रणीतं यत् नीतिशास्त्रं यत् शङ्करः अधिगतवान् तस्य कोऽपि अध्येता ईदृशः नावशिष्टः। अत एव भगवान् शिवः सचिक्षेप तच्छास्त्रं महार्थं ब्रह्मणा कृतं शास्त्रं वैशालाक्षमिति प्रोक्तं तदिन्द्रः तत्प्रतिपद्यते। विशालाक्षाय इंद्राय तत्शास्त्रं ग्राहितवान्। तं शास्त्रं ग्राहितवान्। तत्प्रणीते नीतिशास्त्रे वैशालाक्ष समाख्या कीर्तनात् तस्माद् उपपन्ना इति उत्पन्ना इयं मुक्तव्यवस्था रुद्रस्य क्वचित् नारायणादुत्पत्तिः प्रतिपद्यते क्वचित् चतुर्मुखादित्या इत्यादिकस्य तु कल्पभेदेन व्यवस्था। सा तु
अध्यायान्तिमाधिकरणे पुराण प्रामाण्य व्यवस्थापनावसरे प्रदर्शयिष्यते यदवा संहाररुद्रस्यापि न ब्रह्मणो नारायणाद् वा उत्पत्तिः किन्तु तदंशस्य नीलरोहितरुद्रस्यैव उत्पत्तिः। विश्वाधिपः रुद्रो महर्षि इति श्वेताश्वरश्रुतिं श्रुतिम् उदाहृत्य तत्र भवति विश्वाधिपः रुद्रो महर्षिः हिरण्यगर्भं जनयामास। तत्र हिरण्यगर्भस्य एव तत्र उत्पत्तिर्भवति। पुरा यस्य रुद्रस्य उत्पत्तिः तद्भवति तस्य रुद्रस्य स तु रुद्रः किम् आसीत् नीललोहितः। रुद्रः नीललोहित नाम रुद्रस्य असंख्याता सहस्राणि ये रुद्रादि भूम्यां तेषु असंख्येषु रुद्रेषु नीललोहित नाम रुद्रः अपि भवति। नीललोहिते किं भवति विकिरिद्रवील एकः भवति ग्रामे यस्मिन् नातुरं ये स्मर्यते देवेन्द्रमहाभाग नीलग्रीवाः शशिकण्ठाः द्विविधि नीललोहित विकिरिद्रविलोहित दरिद्रनीललोहितम् आसां प्रजानाम् एकां पशूनां महावीर्मारो भोजनर्गिन्नामवत। तत्र नीललोहितरुद्रस्य उत्पत्तिः स नीललोहितः रुद्रस्य एव रुद्रात् एव समुत्पन्नः। तस्य नीललोहितरुद्रस्य अत्र रुद्र यः संहाररुद्र इति नाम्ना तस्यैव उल्लेखः अत्र भवति और तत्र परमेश्वरस्य न। अस्य सिद्धान्तिना किं साध्यते परमेश्वरस्य सकाशादेव विश्वोत्पत्तिः परमेश्वरस्य एव जगत्कारणं न तु हिरण्यगर्भस्य। पुरा विगते अध्याये किं राद्धान्तितं हिरण्यगर्भस्य अपि जगत्कारणत्वं तदभेदेनैव जगत्कारणत्वं स्वातन्त्र्येण न। तो अस्मिन् पुराणादिस्य अपि उदाहरणानि प्रस्तूय और रुद्रस्य इव हिरण्यगर्भात् नारायणात् देवानाम् उत्पत्तिः ब्रह्मणः सकाशात् देवानाम् उत्पत्तिः शताध्वान ब्राह्मणीयं ब्राह्मणस्य प्रमाणम् उदाहृत्य और रुद्रस्य सकाशात् समेषाम् उत्पत्तिः इति आगमिकः पक्षः अत्र मन्ये अग्रे स्थापयिष्यते। तो अद्य एतावता एव विरमिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्मा परमात्मा। Bente Tomica.